अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकादेशस्य विदेशमन्त्रिणं मार्को रूबियो इत्येतं मिलितवान्। द्वयोः देशयोः मध्ये व्यापारसन्धिम् अभिलक्ष्य जातायाः घोषणायाः अनन्तरम् एतत् मेलनम् अवर्तत महत्त्वपूर्णम्। विदेशमन्त्री तावत् क्रिटिकल मिनरल्स मिनिस्ट्रियल इत्यत्र सम्मेलने अपि कुर्यात् सहभागिताम्। शीर्षन्यायालये विशेषगहनपुनरीक्षण प्रक्रियाम् अभिलक्ष्य वादश्रवणमद्य। पश्चिमबंगालस्य मुख्यमन्त्रिपदासीनायाः ममता बैनर्जी इत्येतस्याः प्रकरणे समाह्वानयाचिकायाः अस्ति विषयः। वादश्रवणावधौ मुख्यमन्त्रिपदासीनायाः न्यायालये उपस्थितेः अस्ति संभावना। संसदः द्वयोः सदनयोः राष्ट्रपतेः अभिभाषणमुद्दिश्य धन्यवादप्रस्तावे अद्यापि समाचरिता स्यात् चर्चा। प्रधानमन्त्री नरेन्द्र मोदी प्रकाशयितुं शक्नोति अद्यैव राष्ट्रपतेः अभिभाषणे निजविचाराम्। संयुक्तराज्यामेरिका ईरान देशयोः मध्ये नैव अवसानमेति संघर्षः। संयुक्तराज्यामेरिका देशेन अरब सागरे मारितम् ईरान देशीयं ड्रोन इति यन्त्रम्। संयुक्तराज्यामेरिका देशस्य नौसेनायाः अधिकारवक्तव्यम् आत्मरक्षार्थम् उत्थापितः पदक्रमः। क्रीडावार्तायाम् अंडर-19 क्रिकेट विश्वकप इत्येतस्यां क्रिकेट क्रीडा प्रतियोगितायाम् अनुक्रमं षष्ठं वारं विजयमनसा खेलिष्यति भारतम्। उपान्त्यचक्रे अद्य अफगानिस्तान दलेन समं भवेत् सामुख्यं। तावत् प्रतियोगितायां साम्प्रतं यावत् अजेयत्वं भजते भारतीयं दलम्। साम्प्रतं वार्ताः विस्तरेण। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकादेशस्य विदेशमन्त्रिणं मार्को रूबियो इत्येतं मिलितवान्। उभयोः देशयोः मध्ये व्यापारसन्धौ घोषणायाः पश्चात् एतत् मेलनं विशेषेण मन्यते। विदेशमन्त्री क्रिटिकल मिनरल्स मिनिस्ट्रियल इत्येतत् परे उपवेशने अपि भागं गृह्णीयात्। नवदिल्ल्यां गतदिने एनडीए अर्थात् राष्ट्रिय जनतान्त्रिक संयुतेः संसदीय दलस्य उपवेशनं समाचरितं गतम्। उपवेशने सांसदाः भारत संयुक्तराज्यामेरिकादेशयोः मध्ये व्यापारसन्धिसम्बद्धायाः सहमतेः स्वागतं कृतवन्तः। एतदर्थं राष्ट्रिय जनतान्त्रिक संयुतेः सांसदाः प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वं प्रशंसितवन्तः। सममेव तत्र रेखाङ्कितं गतं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे जगतः बृहत्तमदेशैः सह भारतस्य वाणिज्यगतानि अनेकानि सहमतिपत्राणि हस्ताक्षरितं गतानि। इंडिया ईयू फ्री ट्रेड एग्रीमेंट का एक सप्ताह के अंदर फिर कल अमेरिका का साथ में जो एग्रीमेंट हुए और जो अनाउंसमेंट हुए टैरिफ में कटौती का, उसको लेकर के देश भर में उत्साह है। तो सांसदों में बहुत उत्साह थे। आज एनडीए पार्लियामेंट्री पार्टी में आदरणीय प्रधानमंत्री नरेंद्र मोदी जी को अभिनंदन किया और उनका मार्गदर्शन में जो ऐतिहासिक ट्रेड डील्स हासिल किए हैं उसके लिए बधाई भी दी है। टोटल 39 देश 39 देशों के साथ फ्री ट्रेड एग्रीमेंट हो गए हैं। ये ऐतिहासिक है। तत्रैव प्रधानमंत्री नरेन्द्र मोदी गतदिने राष्ट्रिय जनतान्त्रिक संयुतेः सांसदैः समं संवादं कृतवान्। प्रधानमंत्री मोदी सामाजिके सञ्जालपटले एक्स इत्यत्र एतस्य उपवेशनस्य छायाचित्राणि संविभाजितवान्। असौ लिखितवान् यत् राष्ट्रिय जनतान्त्रिक संयुतेः संसदीय दलस्य उपवेशने अस्माभिः अनेके विषयाः चर्चिताः। संसदः उभयोः सदनयोः राष्ट्रपतेः अभिभाषणे चर्चा अद्यापि प्रवर्तेत। अद्य चर्चायाः पश्चात् एतस्मिन् अभिभाषणे प्रधानमन्त्री नरेन्द्र मोदी स्वं वक्तव्यं वक्तुमर्हति।
अनेन सहैव लोकसभा राज्यसभयोः अनेकानि प्रमुखाणि विधायिकार्याणि अपि सूचीबद्धानि सन्ति। उभयसदनयोः प्रश्नकालावसरे विभिन्नेभ्यः मन्त्रालयेभ्यः अनेके महत्वाधायि प्रश्नाः अपि स्युः। उच्चतमन्यायालये अद्य पश्चिमबङ्गालराज्ये प्रवर्तमानं विशेषगहनपुनरीक्षणं विरुध्य ममता बैनर्जी इत्येतस्याः याचिकायां श्रवणम् अस्ति। अनेन सहैव एतेन प्रकरणेन सम्बद्धासु अन्यासु याचिकासु अपि अद्यैव वादश्रवणम् अस्ति। एतस्मिन् वादश्रवणकाले तत्र ममता बैनर्जी उपस्थिता भवितुं शक्नोति। प्रधान न्यायाधीशः सूर्यकान्तः, न्यायमूर्तिः जॉय माल्या बागची, न्यायमूर्तिः विपुल एम पंचोली इत्येतेषां पीठं मोस्त्री बानु इत्येतस्य टीएमसी इत्येतस्य सांसदस्य डेरेक ओ ब्रायन इत्येतस्य डोला सेन इत्येतस्य च तिसृषु याचिकासु अपि वादश्रवणम् अस्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः निजगृहराज्यस्य ओडिशानगरस्य 6 दिवसीयां यात्रां करोति। अत्रान्तरे राष्ट्रपतिवर्या ओडिशाराज्यस्य बालासोरस्थले फकीरमोहन विश्वविद्यालयस्य दीक्षान्तसमारोहे सम्मिल्य छात्रेभ्यः प्रमाणपत्राणि प्रदत्तवती। तत्रैव असौ नवनिर्मितस्य सभागृहस्य उद्घाटनमपि कृतवती। अत्रावसरे राष्ट्रपतिना कथितं यत् विश्वविद्यालयैः समावेशिविकासस्य उत्प्रेरकत्वेन कार्यं कर्तव्यम्। Universities have a special responsibility to act as catalysts of inclusive growth, innovation, and social transformation. By nurturing critical thinking, ethical leadership, and research that responds to local and global challenges, institutions of higher learning can shape a future that is sustainable, equitable, and rooted in human values. तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः ओडिशा राज्यस्य यात्रायाः द्वितीये दिने जाजपुर जनपदे देशस्य 18 शक्तिपीठेषु अन्यतमे मातुः विरजामन्दिरे पूजाम् अनुष्ठितवती। सममेव मन्दिरपरिसरे दिवंगतेभ्यः वंशक्रमेभ्यः पिण्डदानमपि विहितवती। प्रधानमन्त्री नरेन्द्र मोदी ऐषमः परीक्षा पे चर्चा इत्येतेन माध्यमेन पुनः एकवारं छात्रैः, शिक्षकैः, अभिभावकैः च समं संवादं करिष्यति। अवधेयं यत् प्रधानमन्त्री दिल्लीं समेत्य देवमोगरा, कोयम्बटूर, रायपुर, गुवाहाटी स्थलेषु अपि परीक्षां सम्मुखीकुर्वद्भिः छात्रैः समं विशेषसत्रेषु चर्चां कृतवान्। इतः पूर्वं प्रधानमन्त्री मोदी सामाजिके सञ्जालपटले एक्स इत्यत्र एकं दृश्यांकनं संविभाज्य कार्यक्रमपरां सूचनां प्रकाशितवान् आसीत्। असौ छात्रैः सह समाचरितायाः चर्चायाः दृश्यांकनं संविभाजयन् सर्वान् अपि प्रोक्तवान् यत् फेब्रुवरी मासस्य 6 दिनाङ्के आयोजयिष्यमाणायाः परीक्षा पे चर्चा इति कार्यक्रमस्य सम्पूर्णमपि संस्करणं द्रष्टुं समाग्रहं करोमि। केंद्रीय मंत्री डॉक्टर जितेन्द्र सिंहः देहल्याम् आयोजिते अटल इनोवेशन मिशन इत्येतत्परे सम्मेलने सम्मिलितः अभवत्। असौ एतस्मिन् सम्मेलने सबलम् उक्तवान् यत् भारतस्य वैज्ञानिकोद्यमिता परिदृश्ये परिवर्तनम् अभवत्। एतद् विश्वस्य बृहत् नवाचाराभियानम् अस्ति। असौ एतदपि उक्तवान् यत् अधुना नवाचारं केवलं महानगरपर्यन्तमेव सीमितं नास्ति। असौ टियर 2, टियर 3 इत्येतेषु च नगरेषु सम्मुखम् आगच्छत् प्रतिभानाम् उल्लेखं कुर्वन् उक्तवान् यत् अटल टिंकरिंग लैब्स इत्येतस्य व्यापकप्रसारेण एतत् परिवर्तनं सम्भवम् अभवत्। After 2014, we had a government in place and a prime minister in place who was open to all these innovative ideas, because to create an innovation you have to have an innovative idea. The concept of Atal Tinkering Labs, the Atal Innovation concept has also gained currency. It's become very popular. In fact, I keep visiting about 2-3 states every week, and I find even in the smaller towns and almost townships, you find small schools coming forward and asking for an Atal Tinkering Lab. So both from the government as well as the non-government sector. So that, I think, speaks volumes about the stakes that you have succeeded in creating.
विश्वस्य बृहत्तरम् अर्थव्यवस्थाद्वयम् इदानीम् एकस्मिन् नवीने आर्थिककेन्द्रे स्तः। भारतं संयुक्तराज्य अमेरिका इत्येतत् अन्तरा प्रस्तावितव्यापारसन्धिः देशद्वयस्य व्यापारिकसम्बन्धान् अभूतपूर्वविस्तारं प्रदातुं विशेषेण मन्यते। एतेन सन्धिना भारतीय श्रम प्रधान विनिर्माणक्षेत्राणि संयुक्तराज्य अमेरिका देशस्य आपणे अवसरान् लभेरन्, येन निर्यातः वर्धेत। आजीविकायाः नवीनद्वाराणि अनावृतानि स्युः। वित्तमन्त्रालये राजस्व सचिवः अरविन्द श्रीवास्तवः एकस्मिन् वक्तव्ये उक्तवान् यत् अयं व्यापारसन्धिः भारतस्य वैश्विकार्थिकभूमिकाम् अतोपि सशक्तां कुर्यात्, उभाभ्यां च देशाभ्यां दीर्घकालिकविकासस्य आधारः स्यात्। अयं सन्धिः मात्रं व्यापारपर्यन्तं सीमितं न भवेत्, अपि तु उच्चेषु उन्नतेषु च प्रौद्योगिकीयक्षेत्रेषु भारत-संयुक्तराज्य अमेरिका इत्यनयोः देशयोः मध्ये परस्परं लाभकारी सहयोगाय अपि नवीनां गतिं दद्यात्। उभयोः देशयोः मध्ये प्रविधि नवाचार निवेशक्षेत्रेषु रणनीतिकसन्धिः अतोपि सुदृढतरा स्यात् इति आशास्यते। संयुक्तराज्य अमेरिका ईरान देशयोः मध्ये नैव अवसानमेति संघर्षः। अत्रान्तरे संयुक्तराज्य अमेरिका देशेन अरब सागरे तत्र ईरान देशीयं ड्रोन इति यन्त्रं मारितम्। संयुक्तराज्य अमेरिका देशस्य नौसेनायाः अधिकारवक्तव्यमपि समागतं। तेन उक्तं यत् आत्मरक्षार्थम् एषः पदक्रमः उत्थापितः। जम्मूकश्मीरप्रदेशस्य श्रीनगरे अथ समग्रायां कश्मीरोपत्यकायां शीतलहरिः प्रवर्तमाना अस्ति। तापमानं तत्र न्यूनताङ्गतं, तस्मात् सामान्यानां जनजीवनं दुष्प्रभावितमस्ति, परं पर्यटकानां रोमाञ्चः यथावत् अस्ति। डल सरोवरस्य पार्श्वे स्थानीयजनाः पर्यटकाः च औष्णवस्त्राणि धृत्वा विहरन्ति। सत्यपि महति शैत्ये पर्यटकानां संख्या न्यूना न जायमाना अस्ति। ते शिकारा इति नौकाविहारस्य अथ विभिन्नाभिः क्रियाभिः आनन्दम् अनुभवन्तः सन्ति। ICC अंडर-19 इत्येतस्याः अन्ताराष्ट्रिय क्रिकेट विश्व चषक स्पर्धायाः द्वितीयं प्रागुपान्त्यचक्रस्तरीयक्रीडायाम् अद्य भारतीयदलम् अफगानिस्तानदलं विरुध्य क्रीडेत्। अधुना यावत् भारतीयदलं श्रृङ्खलायाम् अजेयं स्थितम्। प्रतियोगितायाः इतिहासे भारतम् अधुना यावत् 5 वारम् एतां स्पर्धां विजित्य सर्वोपरि अस्ति। अथापि अफगानिस्तानदलस्यापि एतस्यां स्पर्धायां भद्रं स्थितिम् अस्ति। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।